द्रविणं च मे यन्ता च मे धत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च ब्रह्मश्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे वेदं च मे रयश्च मृतं च मे मृतं च आयुष्मं च मे नामं च मे जीवातुश्च मे दीर्घायुष्मं च मे नमितं च मे अभयं च मे सुखं च चैनं च मे सूषा च मे इडादे बहून्मनुर्यज्ञनी बृहस्पतिरुग्धामदानि एवं वटेषु शेरते तेभ्यः सर्पेभ्यो नमः। इदगुं सर्पेभ्यो हविरस्तु जुष्टम्। आश्वेषा येषामनुयन्ति चेतः ये अन्तरिक्षं पृथिवीं श्रियन्ति तेन सर्पासो हवमानमिष्टाः। ये रोचने सूर्यस्यापि सर्पाः ये दिवं देवीमनुसञ्चरन्ति येषामाश्वेषा अनुयन्ति कामम् तेभ्यः सर्पेभ्यो मधुमज्जुहोमि। निगुस्वैरसमायुतैः कालैरहरित्वमापन्नैः इन्द्रायाहि सहस्रयुक् अग्निर्विभ्राष्टिवसनः वायुश्रेतसि कद्रुकः संवत्सरो विषुवर्णैः नित्यास्तेऽनुसरास्तव सुब्रह्मण्योऽहं सुब्रह्मण्योऽहं सुब्रह्मण्यो नमः। ॐ परब्रह्मणे नमः। ॐ वेदगर्भाय नमः। ॐ विराट्सुताय नमः। ॐ पुलिन्दकन्याभर्त्रे नमः। ॐ महासारस्वतावृताय नमः। ॐ आश्रिताखिलदात्रे नमः। ॐ जोरघ्नाय नमः। ॐ रोगनाशनाय नमः। ॐ अनन्तमूर्तये नमः। ॐ आनन्दाय नमः। ॐ शिखण्डीकृतकेतनाय नमः। ॐ डम्भाय नमः। ॐ परमडम्भाय नमः। ॐ महाडम्बाय नमः। ॐ वृषाकपये नमः। ॐ कारणोपात्तदेहाय नमः। ॐ कारणातीतविग्रहाय नमः। ॐ अनीश्वराय नमः। ॐ अमृताय नमः। ॐ प्राणाय नमः। ॐ प्राणायामपरायणाय नमः। ॐ विरुद्धहन्त्रे नमः। ॐ वीरघ्नाय नमः। ॐ रक्तास्याय नमः। ॐ श्याम चार चतुर्भुज दस भुज अति सोए स्वामी दस भुज अति सोए त्रिगुण रूप त्रिगुण रूप निरहरता त्रिभुवन मन मोहे ओम जय अक्षमाल वनमाल मुंडमा पुरारी कंसार ओम जय शिव ओंकारा। All family quickly. प्रणवाक्षर में शोभित ओम जय शिव ओम जो कोई नर गावे स्वामी जो कोई नर गावे शिवानंद स्वामी। गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। ॐ महायोगिनी विद्महे ब्रह्मपुत्रीं च धीमहि तन्नो देवी प्रचोदयात्। ॐ देवदेवाय विद्महे अवधूताय धीमहि तन्नो वासुदेवानन्द प्रचोदयात्। ॐ हे गुरु हे महादेवी मात प्रणवरूपिणि अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष वासं मतली रक्ष रक्ष। जय बोलो श्री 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 वासुदेवानंद स्वामी की జై. నాగేశ్వరమ్మకు జై. మాతామహి సౌభాగ్యమ్మకు జై. నీరాజన మంత్రం. गायन्ति यं सामगा ध्यानावस्थितगतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः देवाय तस्मै नमः देवाय तस्मै नमः। ॐ गुरु ब्रह्मा गुरु विष्णु गुरुदेवो महेश्वर गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। ॐ महायोगिनी विद्महे ब्रह्मपुत्री च धीमहि तन्नो देवी प्रचोदयात्। ॐ देवदेवाय विद्महे अवधूताय धीमहि तन्नो वासुदेवानन्द प्रचोदयात्।